शतमानम्। श्रीगुरुं विठ्ठलानन्दं परात्परजगत्प्रभुं त्रैलोक्यव्यापकं देवं शुद्धमत्यन्तनिर्मलं। सूत उवाच शिरो मे विठ्ठलः पातु कपोलो मुद्गरप्रियः नेत्रयोर्विष्णुरूपी च वैकुण्ठो घ्राणमेव च मुखं पातु मुनिसेव्यो दन्तपङ्क्तिं सुरेश्वरः विद्याधीशस्तु मे जिह्वां कण्ठं विश्वेशवन्दितः व्यापको हृदयं पातु स्कन्धो पातु सुखप्रदः भुजो मे नृहरिः पातु करो च सुरनायकः मध्यं पातु सुराधीशो नाभिं पातु सुरालयः सूरवन्द्यः कटिं पातु जानुनी कमलासनः जङ्घे पातु ऋषिकेशः पादो पातु त्रिविक्रमः अखिलं च शरीरं मे पातं गोविन्दमाधवौ अकारो व्यापको विष्णु रक्षरात्मक एव च पावकः सर्वपापानां मकाराय नमो नमः तारकः सर्वभूतानां धर्मशास्त्रेषु गीयते पुनातु विश्वभुवनात् ओंकाराय नमो नमः मूलप्रकृतिरूपाय महामाया च वैष्णवी तस्य बीजेन संयुक्तो यकाराय नमो नमः वैकुण्ठाधिपतिः साक्षात् वैकुण्ठपददायकः वैजयन्ती समायुक्तो विकाराय नमो नमः स्नातः सर्वेषु तीर्थेषु पूतो यज्ञादिकर्मसु पावनो द्विजपङ्क्तीनां टकाराय नमो नमः वाहनं गरुडो यस्य भुजङ्गशयनं तथा वामभागे च लक्ष्मीश्च लकाराय नमो नमः नारदादिसमायुक्तं वैष्णवं परमं पदं लभते मानवो नित्यं वैष्णवं धर्ममाश्रितः व्याधयो विलयं यान्ति पूर्वकर्मसमुद्भवाः भूतानि च पलायन्ते मन्त्रोपासकदर्शनात् इदं षडक्षरं स्तोत्रं यो जपेत् श्रद्धयान्वितः विष्णुसायुज्यमाप्नोति सत्यं सत्यं न संशयः इति श्रीपद्मपुराणे सूतशौनकसंवादे विठ्ठलकवचम्।